ॐ नमः शिवा नमस्तुभ्यं भगवते शङ्कराय महात्मने जगदुत्पत्तिविनाशाणां हेतवे मोक्षहेतवे सर्वदेवाधिदेवाय पार्वतीपतये नमः योगी मुनीन्द्राणां त्वमेव परमागती ब्रह्माण्डगोलके देव दयालूनां त्वमग्रणी अत एव पीतं त्वया हालाहलं विषं गङ्गाधरमहादेव महादेव कृतमस्तक परमेश्वर मां पाहि वयं वारय वारय सर्वपापं प्रशमय निवारय दुःखं हर हराशेषं मृत्युं विद्रावयध्रुतं स्तुतिं कर्तुं न मे शक्तिस्तव वाग्त्यगोचर देहि सत्सङ्गतिं भिन्तं निश्चलं त्वयि शङ्कर सर्वारिष्टं परिहर सर्वशत्रून् विनाशय दारिद्र्यं हर सर्वेश सर्वान् कामान् प्रपूरय मुखे नाम रूपं हृदये त्वत्पदाम्भुजं ममास्तु ते नमः साम्ब प्रसन्नो भव सर्वदा त्वदर्शनविधि ज्ञाने न भक्तिस्त्वयि मे हृदि अथाप्यन्विग्रहाणेश केवलं दययोद्धर